श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री रंगनाथ पादुका सहस्रम मुक्ता पत्तदिः अष्टादशी बद्धानां यत्र नित्यानां मुक्तानां ईश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्धयतु पादुका बद्धानां यत्र नित्यानां मुक्तानां ईश्वरस्य च प्रत्यक्षं शेषशेषित्वं सा मे सिद्धयतु पादुका तव रङ्गधुरीन पादरक्षे विमला मौक्तिक पद्धतिर्विभाति सुहृदी त्वयि साधितापवर्गैः समये संक्रमितेव साधुकृत्या शरणागतसस्यमालिनीयं तव मुक्तामनिरश्मिनिर्झरौगैः ननु रङ्गधुरीन पादरक्षे जगति नित्यमदैव मातृकाभूत् अधिविष्णुपदं परिस्फुरन्ति नवमुक्तामणि निर्मलप्रकाशा परिपुष्यसि मङ्गलानि पुंसां प्रतिपच्चन्द्रकलेव पादुके त्वम् निहिता नवमौक्तिकावलिस्त्वाम् अभितः काञ्चन पादुके मुरारेः नखचन्द्रमसां पदाश्रितानां प्रतिमा चन्द्र परम्परेव भाति समताम् उपैति वपुषापि सदा भवदीयमौक्तिकमहश्चुरिता हरिपादुके हरिपदोद्भवया कनकापगा सुरपुरापगया तव रङ्गचन्द्रतपनीय पादुके विमला सुमुद्वहति मौक्तिकावलिः चरणारविन्दनखचन्द्रमण्डल प्रणयोपयातनवतारकारुचिम् चन्द्रचूडमकुटेन लालिता चारुमौक्तिकमयूखपाण्डरा रङ्गनाथ पदपद्मसङ्गिनी लक्ष्यसे सुरधुनीव पादुके ये भजन्ति भवतीं तवैव ते मौक्तिकद्युतिविकल्पगङ्गया वर्धयन्ति मधुवैरिपादुके मौलिचन्द्र शकलस्य चन्द्रिकां मुक्तामयूकैर्नियतं त्वदीयैर् आपूरयिष्यन् नवतं स चन्द्रम् बिभर्तिरङ्गेश्वर पादरक्षे देवो महान् दर्शित सन्नतिस्त्वाम् परिष्कृता मौक्तिकरश्मिजालैः पदस्य गोप्त्री भवती मुरारेः भवत्यनेकोर्नि समाकुलानां पुंसां तमः सागरपोतपात्री रङ्गेश पादप्रतिपन्न भोगां रत्नानुविद्धैर्महितां शिरोभिः मुक्तावधातां मणिपादुके त्वां मूर्तिं भुजङ्गाधिपते प्रसीमः मुकुन्द पादावनि मौक्तिकैस्ते ज्योत्स्नामयं विश्वमिदं दिवापि वैमानिकानां न भजन्ति येन व्याकोचताम् अञ्जलिपद्मकोशाः समाश्रितानाम् अनगां विशुद्धिं त्रासव्यपायं च वितन्वती त्वम् सायुज्यमापादयसि स्वकीयैर्मुक्तामयूखैर्नियतं
मुक्ताफलैर्माधव पादुके नः अवैमि पादावनि मौक्तिकानां कीर्णामुदग्रै किरणप्ररोहैः यात्रोत्सवार्थं विहिता मुरारेर् अभङ्गुराम् अङ्गुरपालिकां त्वाम् शिवत्वहेतुं सकलस्य जन्तोः स्रोतो विशेषै सुभगाम् असख्यैः मुक्तामयूकै सुरसिन्धुमन्याम् पुष्णासि रङ्गेश्वर पादुके त्वम् रङ्गेशयानस्य पदावनि त्वाम् लावण्य सिन्धो सविदे निषण्णाम् परिस्फुरन्मौक्तिकजालदृश्याम् प्रसूतिभिन्नाम् प्रतियन्ति शुक्तिम् अवैमि रङ्गेश्वर पादरक्षे मुक्ताफलानि त्वयि निस्तुलानि तेनैव कल्पान्तरतारकानाम् उक्तानि बीजानि जगद्विधात्रा विक्रम्यमाणम् अभवत्क्षणमन्तरिक्षम् माया विना भगवता मणिपादरक्षे व्योमापगा विपुल उद्भुत दर्शनीयैः मुक्ताफलैस्तव शुभै पुनरुक्तकारम् लक्ष्मी विहार रसिकेन पदावनि त्वम् रक्षाविधौ भगवता जगतो नियुक्ता सत्वं तदर्हमिव दर्शयसि प्रभूतम् मुक्तामयूकनिकरेण विसृत्वरेण पादार्पणेन भवतीं प्रतिपद्यमाने श्रीरङ्गचन्द्रमसि सम्भृत मौक्तिकश्रीः अङ्गीकरोषि चरणावनिकान्तिमग्र्याम् अद्विद्यमान कुमुदेव कुमुद्वती त्वम् त्रय्यन्त हर्म्यतलवर्णसुधायितेन ज्योत्स्ना विकल्पितरुचा मणिपादुके त्वम् मुक्तामयी मुरभिदङ्घ्रिसरोजभाजाम् वर्णेन ते शमयसीव सतामवर्णम् वैकुण्ठपातनकवासनयेव नित्यम् पादावनि प्रसुवते तव मौक्तिकानि अच्छिन्नतापशमनाय समाश्रितानाम् आलोकमण्डलमिषादमृतप्रवाहम् रामानुवृत्तिजटिले भरतस्य मौळौ रङ्गादिराजपदपङ्कजरक्षिणि त्वम् एकातपत्रितजगत्त्रितया द्वितीयम् मुक्तांशुभिः कृतवती नवमातपत्रम् पादावनि स्फुटमयूक मधुप्रवाह मुग्धा परिस्फुरति मौक्तिकपद्धतिस्ते रूढस्य रङ्गपतिपादसरोजमध्ये रेखात्मन सुरतरोरिव पुष्पपङ्क्तिः आम्रेडितै पदनकेन्दुरुचा मनोज्ञैः मुक्तांशुभिर्मुरभिदो मणिपादुके त्वम् स्वाभाविकीं सकलजन्तुषु सार्वभौमीं प्रायप्रसक्तिममलां प्रकटीकरोषि निस्सीमपङ्कमलिनम्
हृदयं मदीयं नातस्य रङ्गवसतेर् अधिरोढुमिच्छोः मातस्तवैव सहसा मणिपादरक्षे मुक्तांशव स्फटिकसौधतुलां नयन्तीं श्यामा तनुर्भगवतः प्रतिपन्नतारा त्वं चन्द्रिका विमलमौक्तिकदर्शनीया स्थानेतदेतदुभयं मणिपादरक्षे बोधं क्षणान् नयति बुद्धिकुमुद्वतीं नः उद्घाटपङ्गशमनैर्मणिपादरक्षे मुक्तांशुभिर्मुरबिदो नकरश्मिभिन्नैः चूडापदेषु निहिता त्रिदशेश्वराणां तीर्थोदकै स्नपयसीव पदार्थिनस्त्वान् रङ्गेशपादनखचन्द्रसुधानुलेपं सम्प्राप्य सिद्धगुलिका इव तावकीनाः संसारसञ्ज्वरजुषां मणिपादरक्षे सञ्जीवनाय जगतां प्रभवन्ति मुक्ताः भावोत्तरैरधिगता भरतप्रधानैः प्रत्युक्त मौक्तिक विषेण विकीर्णपुष्पा रङ्गेश्वरस्य नियतं त्वयि लास्य भाजो रङ्गस्थलीव ललिता मणिपादुके त्वम् मन्ये मुकुन्द चरणावनिमौलिदेशे विन्यस्य देवि भवतीं विनतस्य शम्भोः आपादयन्ति अधिकृता प्रतिपन्नतारं चूडातुषारकिरणं तव मौक्तिकौगैः पद्मापतेर्विहरत प्रियमाचरन्ति मुक्ता मयूखनिवहै पुरतो विकीर्णैः कन्दानि काञ्चन पदावनिबध्निनीनां मन्ये विनिक्षिपसि मन्दिर दीर्घिकासु आशस्य नूनमनगां मणिपादरक्षे चन्द्रस्य वारिधिसुता सहजस्य वृद्धिं धात्रीं मुकुन्दपदयोर् अनपायिनीं त्वां ज्योत्स्ना समाश्रयति मौक्तिकपङ्क्तिलक्ष्यात् ये नामकेऽपि भवतीं विनयावनम्रैः उत्तंसयन्ति कृतिनः क्षणमुत्तमाङ्गैः ऋच्छन्ति रङ्गनृपतेर्मणिपादरक्षे तन्मौक्तिकौगन नियताम् इह ते विशुद्धिम् अनुदिन ललितानाम् अङ्गुली पल्लवानां जनित मुकुल शोभैर्देवी मुक्ता फलैस्त्वं प्रकटयसि जनानां पादुके रङ्गभर्तुः पदसरसिजरेका पाञ्चजन्य प्रसूतिम् बलिविमतन वेला व्यापिनस्तस्य विष्णोः पदसरसिजमाध्वी पावनी देवी नूनम् जनन समय लग्नां जाह्नवी तावकानां वहति चरण रक्षे वासनां मौक्तिकानां मधुरिपु पदमित्रैर्
वैरमिन्दो सरोजैः शमयितुमिव तारा सेवमानाश्चिरं त्वाम् प्रचुरकिरणपूरा पादुके संश्रितानां कलिकलुषशेषं शालयन्तीव मुक्ताः मुकुलितपरितापां प्राणिनां मौक्तिकैस्वैः अमृतमिव दुहानाम् आद्रिये पादुके त्वाम् विशदर्पणपङ्क्रिय प्रभावेन मन्ये ललितनटनयोग्यं रङ्गमासीन्मुरारेः मुकुलितपरितापां प्राणिनां मौक्तिकैस्वैः अमृतमिव दुहानाम् आद्रिये पादुके त्वाम् विशदर्पणपङ्क्रिर्यत् प्रभावेन मन्ये ललितनटनयोग्यं रङ्गमासीन्मुरारेः सकृदपि विनतानां त्रासम् उन्मूलयन्तीं त्रिभुवनमहनीयां त्वाम् उपाश्रित्य नूनम् न जगति निजकान्तिं पादुके रङ्गभर्तुः चरणकमनिनां सन्निधौ मौक्तिकानि भुवनम् इदम् अशेषं बिभ्रतो रङ्गभर्तुः पदकमलमिदं ते पादुके धारयन्त्याः चिरविहरणकेदात् संवृतानां भजन्ति श्रमजलकणिकानां सम्पदं मौक्तिकानि प्रकटित यशसां ते पादुके रङ्गभर्तुः द्विगुणित नखचन्द्र ज्योतिषां मौक्तिकानां करणविलयवेला कातरस्यास्य जन्तोः शमयति परितापं शाश्वती चन्द्रिकेयम् दिव्यं धाम स्थिरमभियतां देवी मुक्तामनीनां मध्ये कश्चिद् भवति मधुजित् पादुके तावकानां न्यस्तो नित्यं निजगुणगण व्यक्तिहेतोर्भवत्याम् आत्मज्योतिषमिततमसां योगिनाम् अन्तरात्मा शुद्धे नित्यं स्थिरपरिणतां देवी विष्णोपदे त्वाम् आस्तानीं ताम् अमितविभवां पादुके तर्कयामि आलोकैस्वै भुवनमखिलं दीपवद् व्याप्य कामं मुक्ता शुद्धिं यदुपसदनाद् बिभ्रति त्रासहीनाः प्राप्ता शौरे शरणकमलं पादुके भक्तिभाजां प्रत्यादेष्टुं किमपि वृजिनं प्रापितां मौलिभागम् देवेन त्वं दशशतदृशा दन्तिराजस्य दत्ते मूर्धन्यस्ता मुखपटरुचिं मौक्तिकानां प्रभाभिः तव हरिपादुके प्रतुलमौक्तिक रत्नभुवः
प्रचलद मर्त्य सिन्धुलहरी सह धर्मचराः पदमजरामरं विदधते कथमम्बसताम् प्रणतसि सुरेन्द्रमौळि फलितं करणाकिरणाः कपर्धे कस्यापि क्षितिधरपदत्रायिणी तथा मुहुर्गङ्गामन्यां शरति तव मुक्ता मणिमहः मुधारम्भकुम्भस्थलमनुकलं सिञ्चति यथा निरालम्बो लम्बोदरकलभशुण्डालचुलकः मुकुन्दपदरक्षिणि प्रगुणदीप्तयस्तावकाः शरन्त्यमृतनिर्झरं कमपि मौक्तिकग्रन्थयः मनागपि मनीषिणो यदनु शङ्किनस्तत्क्षणात् जरामरणदन्तुरं जगति हन्त तापत्रयम् मुकुन्दपदरक्षिणि प्रगुणदीप्तयस्तावकाः शरन्त्यमृतनिर्झरं कमपि ग्रन्थयः मनागपि मनीषिणो यदनुषङ्गिनस्तत्क्षणात् जरामरणध्वन्तुरं जगति हन्त तापत्रयम् देवश्रीपदलाक्ष्यात् तिलकिता तिष्ठत्युपैर्येव ते गौरीपादसरोजयावकदनी मूले समालक्ष्यते इत्थं जल्पति दुर्मदान्मुरबिद शुद्धान्तचेटी जने प्रायस्त्वं मणिपादुके प्रहसिता मुक्ता मयूकच्चलात् देवश्रीपदलाक्ष्या तिलकितस्तिष्ठत्युपर्येव ते गौरीपादसरोजयावकदनी मूले समालक्ष्यते इत्थं जल्पति दुर्मदान्मुरबिद शुद्धान्तचेटी जने प्रायस्त्वं मणिपादुके प्रहसिता मुक्ता मयूकच्चलात् रङ्गेश चरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सह्यजात् द्वीपम् रङ्गेश चरणरक्षा सा मे विदधातु शाश्वतीं शुद्धिं यन्मौक्तिकप्रभाभिः श्वेतद्वीपमिव सख्यजाद्वीपम् इति श्री रङ्गनाथ पादुका सहस्री मुक्ता पत्तदिः अष्टादशी।